नमः परम ऋषिभ्यो नमः परम ऋषिभ्यः। को नाम संस्कृतज्ञः भारतीयः वा कालिदासकवेः अभिज्ञानशाकुन्तलनाटकस्य नाम न श्रुतवान् स्यात्। यतोहि अस्माकं राष्ट्रकविः कालिदासः। वाल्मीकेः पश्चात् व्यासादप्यर्वाचीने काले भारतस्य समग्रं चित्रणं कालिदासकाव्येष्वेव लभ्यते। यद्यपि वयं रवीन्द्रनाथ ठाकुरं राष्ट्रकविरिति उल्लिखामः, तथापि वास्तविकं राष्ट्रकवित्वं कालिदासे एव भवति। इतरैः राष्ट्रकविभिः समग्रस्य भारतस्य चित्रणमपि न विहितं, परन्तु कालिदासकृतिषु समग्र राष्ट्रस्य भौगोलिकं चित्रणं, सांस्कृतिकं चित्रणं च यथावत् लभ्यते। सारांशतया संस्कृत भाषा सर्वैर्भारतीयैरादरणीया भाषा, एवमेव भारतीयैः सर्वैरादरणीयः कविः नाम कालिदासः। भारतीय संस्कृति सारं लब्धुम् इच्छवः अवश्यं कालिदासकृतीः पठेयुः। रघुवंश कुमारसम्भव शाकुन्तल आख्य कृतित्रयस्य सम्यक् अभ्यसनेन भारतीय संस्कृति सारः भृशं ज्ञायेत एव। तदास्तां नाम अभिज्ञानशाकुन्तल नाटकस्य लघुप्रसङ्गस्य एकस्य अध्ययनं प्रकृता स्मो वयम् अत्र। प्रसिद्धश्लोकोऽयं श्रुत एव भवद्भिः। काव्येषु नाटकं रम्यं, तत्र रम्या शकुन्तला, तत्रापि च चतुर्थोऽङ्कः, तत्र श्लोकचतुष्टयम् इति। अस्माभिः जिज्ञासितो विषयो अत्र न श्लोकचतुष्टयं, किन्तु तत्पूर्वभावी कश्चन विशिष्टः प्रसङ्गः, योऽपि श्लोकचतुष्टयस्य अस्य तीक्ष्णतां पाय्ञन्सि उपोद्बलयति। यद्यपि श्लोकचतुष्टयस्य स्वस्यैव स्वारस्यं, स्वतो रसभरितत्वं वरीवर्ति, तथापि दुर्वासशापप्रसङ्गेन हेतुना तत्रत्यः कारुण्यभावः काष्ठां परामधिरोहति इत्यत्र न संशयलेशः। दुर्वासो महर्षेः शापः साधारण इव एव भाति आपाततः, परन्तु तस्य औग्र्यं पश्चादेव निभालयामो वयं। विशेषतश्च पञ्चमाङ्कप्रसङ्गे यत्र शकुन्तला प्रत्याख्यानं वयं साक्षात् कुर्मः। अतो ह्यपरा काचन उक्तिः अस्ति, शाकुन्तलचतुर्थोऽङ्कः सर्वोत्कृष्ट इति प्रथा न सर्वसम्मता, यस्मात् पञ्चमोऽस्ति ततोऽधिकः इति। एवञ्च यद्वत् यत्र याति शकुन्तला इति चतुर्थाङ्कस्य विशेषः भवति, एवमेव तस्य पञ्चमाङ्कस्य गरिमाणं व्याख्याति यत्र त्यक्ता शकुन्तला इत्युक्तिः। यतोहि अत्रैव खलु दुर्वासो मुनेः शापस्य फलं कीदृक्षम् इति साक्षात् वयं समीक्षामहे। एवञ्च चतुर्थाङ्कस्य करुणरसं, पञ्चमाङ्कस्यापि भयानककरुण अद्भुतरसानाम् अंशांश्च यद्वयम् अनुभवामः, तत्र सर्वत्रापि दुर्वासशाप प्रसङ्गस्यैव परिणामान् वयम् आलोकयामः। न केवलम् अनयोरङ्गयोः, अपि तु सप्तमाङ्कयोः अपि प्रसङ्गस्यास्य प्रभावः दरीदृश्यते एव। षष्ठाङ्के अङ्गुलीकप्राप्तेरनन्तरं दुष्यन्तकृतं शकुन्तला स्मरणं, तन्निमित्तको विस्तृतो विलापः इत्यादिकं वयं विलोकयाम एव। सप्तमे अङ्के दुर्वासशापस्य कण्ठोक्तिरेव लक्ष्यते, यथा मारीचोक्तिः दुष्यन्तम् अधिकृत्य। तत्र यत् ध्यानादवगतोऽस्मि, दुर्वासशापादियं तपस्विनी सहधर्मचारिणी त्वया प्रत्यादिष्टा
नान्यथा इति स चायमङ्गुलीक दर्शनावसानः इति च। एवमेव शकुन्तलामधिकृत्यापि तैरेवोक्तं। पूर्वमुल्लिखितं तु दुष्यन्तमधिकृत्य मारीचेन उक्तं, मुनिना उक्तम्। अत्र च शकुन्तलामधिकृत्यापि तैरेवोक्तं शापादसि प्रतिहता स्मृतिरोधरूक्षे भर्तरि इत्यादिकम्। तत्र शापादसि प्रतिहता इति शकुन्तला प्रत्याख्यानस्य हेतुभूतं शापप्रसङ्गं सः तत्र स्मारयति। एवञ्च तपःप्रभावात् प्रत्यक्षं सर्वमेव तत्र भवतः इति कण्वमुनिं निर्दिश्याप्युक्तम्। इत्युक्ते कण्वमुनिरपि शापवृत्तान्तम् एतत् ज्ञातवान् तपःप्रभावात् इति तत्र स्पष्टीभवति। एवं तर्हि दुर्वासशापप्रसङ्गम् अनु सर्वे अङ्काः चतुर्थ पंचम षष्ठ सप्तमाङ्काः प्रसङ्गम् अमुमेव आधारीकुर्वन्ति इति स्पष्टं जातम्। शाकुन्तलं नाम अङ्कसप्तकयुक्तं नाटकम्। नाटकेऽस्मिन् मध्यभागम् अलङ्करोति प्रसङ्ग एषः दुर्वासशापप्रसङ्गः। न केवलं चतुर्थोऽङ्कः सप्तसु मध्यभूत इति, किन्तर्हि केन्द्रभूतता चाप्यस्य प्रसङ्गस्य अस्माभिः साक्षात्कर्तुं शक्यते। वस्तुतस्तु संक्षिप्तोऽयं प्रसङ्गः पुटत्रयात्मकः, ततो अल्पीयान् वा शतपुटात्मके शाकुन्तलनाटके 3% तावदेव तत्र तस्य भागः। वस्तुतस्तु दुर्वासाः रङ्गे नैव लोचनगोचरी भवति। पारोक्ष्येण तस्य श्लोक एकः श्रूयते, तावानेव। एवञ्च ऋते अनसूयां न कोऽप्यपरः काचिदन्या वा तं मुनिं पश्यति, तेन सह सल्लपते वा। श्लोकैकमात्रकं तर्हि दुर्वाससः प्रसङ्गे दुर्वाससो भाषितं। वस्तुतस्तु आद्याङ्केष्वपि अस्य प्रसङ्गस्य रङ्गनिर्माणं किञ्चिदिव सञ्जातं लक्षिते। तच्च अग्रे शक्यते चेत् सूचयामः। शाकुन्तलचतुर्थाङ्कस्य विष्कम्भक एव प्रसङ्गस्य अस्य स्थानं। भयानकरसेन किञ्चित् रञ्जिता तृतीयाङ्कस्य परिसमाप्तिः। यदुक्तं तत्र सायन्तने सवनकर्मणि सम्प्रवृत्ते वेदिं हुताशनवतीं परितः प्रियस्ताः छायाश्चरन्ति बौधा भयमादधानाः सन्ध्यापयोदकपिशाः पिशिताशनानाम् इति। तत्र पिशिताशनानां छायाः तत्र चरन्ति इति, आसुरी छाया काचन तत्र लक्षिता इति। तादृशेन भयानकरसप्रसङ्गेन तस्य तृतीयाङ्कस्य समाप्तिः लक्षिता अस्ति। तृतीये अङ्के यद्यपि दुष्यन्तशकुन्तलयोः प्रणयप्रसङ्गः विस्तरेण निरूपितः, तथापि अन्तिमे भागे भयानकरसेन समाप्तिः तत्र लक्ष्यते। ऋषिकुमारकाभ्यां प्रार्थित आसीत् दुष्यन्तः तपोवने स्थित्वा यज्ञं परिरक्षितुं। कण्वमुनेरभावे राजर्षेर्दुष्यन्तस्य सान्निध्यात् विघ्न अपोहनं साधितम्। चतुर्थाङ्क विष्कम्भके ज्ञायते यत् अस्मिन्नेव दिने स राजर्षिः इष्टिं परिसमाप्य यज्ञं परिसमाप्य ऋषिभिर्विसर्जितः इति। यस्मिन् दिवसे दुष्यन्तनिर्गमनं सञ्जातं तस्मिन्नेव दिने दुर्वासा महर्षिः आगतः इत्यहो दैववैपरीत्यं शकुन्तलायाः। अत्रत्यः कथाभागः
साधारणेन सर्वविदितः इति नात्र विस्तृतं प्रपञ्चनम् उपपन्नम् इह। सारांशेन यदा महर्षिर्दुर्वासाः कण्वतपोवनम् आयाति तदा दुष्यन्तगतमानसा शकुन्तला अतो हेतोः मुनिम् आगतं न ज्ञातवत्येव सा अतिथि विषये औदासीन्यं तस्याः अक्षममाणो मुनिः शपथिताम्। अनसूया तावत् तत्समीपं धावित्वा क्षमां याचते। शापान्तस्य सूचनं निर्दिश्य मुनिः अन्तर्धत्ते। शापः समस्या, समस्या परिहारोऽपि मुनिनैव सूचितः इति समाहिते सख्यौ सारभूततया एतावानेव प्रसङ्गः। तत्र सर्वं प्रकटमेव। तर्हि रहस्यमिति किमपि यत् शीर्षिकायां सूचितं तत् कीदृशम् इत्येकः प्रश्नः। प्रसङ्गसम्बद्धाः अपरे प्रश्नाः अपि भवन्ति। कुतः खलु ऋषयः शापं प्रयच्छन्ति? ऋषयो हि तपसा प्रसिद्धाः। तपस्यमानानां ईदृक्षाः कोपप्रसङ्गाः कुतो लक्ष्यन्ते? साधारणगृहस्थाः अपि क्षमागुणैर्भूषिताः तत्र तत्र लक्ष्यन्ते काव्येषु लोके च। किं तर्हि तदृषीणाम् औन्नत्यं यत् क्षणैव कुप्यन्ति? अपरः प्रश्नः शकुन्तला विषयकः। तस्याः दुष्यन्ते प्रणयिता च अतर्कितोपनता। एवञ्च यस्मिन् दिवसे दुष्यन्तः तपोवनान् निर्गच्छति तस्मिन् दिने तावत् विशेषेण तद्गतमानसा सा इति किमत्र आश्चर्यम्? या च सहजा स्थितिः तद्विषये मुनेः अनुक्रोशो अपेक्षितः। तत्र किमर्थं नाम ऋषिः तस्या विषये अतीव क्रुद्धः? यद्यसौ ऋषिः तर्हि शकुन्तलायाः परिस्थितिः मनस्थितिश्च का इति किमसा ऊहितुं न प्रभवति? किं तर्हि तपस्सामर्थ्यम् अस्य महर्षेः? तपः प्रभावाद् विदितम् इति कण्वमहर्षिणा विदितं कण्वमहर्षिणा इति शृणुमः वयं मारीचोक्त्या सप्तमाङ्के। एवं यत् कश्यप काश्यपाभ्यां वेदितुं शक्यते तपः प्रभावात् तन्न किं वेत्तुं समर्थो दुर्वासाः? किन्न सीतायाः रामपरित्यक्तायाः विषये वाल्मीकिः प्रणिधानबलात् सर्वं नावगच्छति? मुनिभिर्नाम सानुक्रोशैर्न भाव्यं किम्? महाभारतस्य अन्तिमः सन्देश एव सानुक्रोशपरैर्भाव्यम् इति ननु? दया किं नात्मगुणः? श्रूयते हि सुभाषितं निर्गुणेष्वपि सत्त्वेषु दयां कुर्वन्ति साधवः न हि संहरते ज्योत्स्नां चन्द्रश्चण्डालवेश्मसु इति। एवञ्च यदि निर्गुणेष्वपि भूतेषु दयां कुर्वन्ति साधवः तर्हि का कथा शकुन्तलायाः? ऋषिर्नाम शापानुग्रहयो शक्तः इति श्रूयते। दुर्वाससो मुनेर्विषये तावत् केवलं शापस्यैव प्रसक्तिः किम्? किं स्वित् सानुग्रहोऽसौ मुनिः क्वापि? कामयेष क्रोधयेष इति अमू वैरित्वेनैव निरूपितौ गीतायां। क्रोधं जहि जहीहि जहिहि इति सर्वेषाम् उपदेष्टारः ऋषयः कुतस्वित् कोपस्यास्पदं भवन्ति? क्रुद्धो हन्याद् गुरूनपि इति रामायणीयं वाक्यं। परुषया वाचा गुरून् निन्देत् हन्यात् किम् अकार्यं क्रुद्धो न कुर्यात्
इति प्रश्नस्तत्रत्य एव। साधारणजनानामपि विषये निगृहीतक्रोधैर्भाव्यम् इत्युपदिश्यमाने कामक्रोधलोभमोहमदमात्सर्याणाम् अरिषड्वर्गतया प्रतिपाद्यमानत्वे स्थिते किं स्विदौदग्र्यम् अस्य महर्षेः। एवञ्च रामायणे रामस्य विषये वाल्मीकि वदति क्रोधमाहारयत् तीव्रम् इति। आहार्यत्वं तस्य क्रोधस्य न सहजत्वं। क्षत्रियः खलु रामः। क्षत्रियस्य एव ईदृशः संयमः चेत् मुनेः कुतो न स्यात्। का कथा औदग्र्यस्य दुर्वाससः केवलम् औग्र्यस्यैव कथा ऋषेरस्य। अन्ये मुनयस्तावत् काले कुप्यन्ति। अयं पुनः शीघ्रकोपः। तपसा मनसः संयमने सम्यक् साधिते तादृशकोपस्य का स्याद् वार्ता। एवञ्च शकुन्तला विषयमेव पश्यन्तु भवन्तः। सा नाम बाला। तस्याः विवाहः गान्धर्वेण विधिना एष्वेव दिनेषु सम्पन्नः। पतिश्च दुष्यन्तः प्रसक्ते दिने एव हस्तिनपुरं यातः। अतो हि हेतोः तस्याः स्वान्तं तल्लीनं दुष्यन्तलीनं सञ्जातम्। न हि परपुरुषरतिविषयिण्यां चिन्तायां सा मग्ना स्वमेव भर्तारं प्रति रहितं स्वकं मनः तया। तर्हि तस्याः अपराधः। एवञ्च तपस्विकन्यका काचन राजानं कञ्चन परिणीतवती इत्युक्ते तस्याः चिन्ता सन्ततिः आत्मनो भविष्यति काले जीवनं कथं भवेत् इति तत्रैव मनोस्याः चिन्ता व्यापृतम् इत्यत्र किं न स्यात् आश्चर्यम्। भविष्यति काले मदीयं जीवनं कीदृशं भवेत् इति तादृशी चिन्ता शकुन्तलायाः अत्यन्तं सहजा। यतोहि राज्ञां परिसरः कीदृशः भवति इति केवलम् ऊहस्य विषयः तस्याः, न कदाचित् प्रत्यक्षीकृतः। तस्मात् मदीयं भावि जीवनं कीदृशं भवेत् इति विषये तस्याः चिन्तनम् अत्यन्तसहजतया तत्र मग्नं च इत्यत्र किम् आश्चर्यम्। अपरञ्च यथापराधदण्डानाम् इति वचनं शृणुमो वयं किल। प्रभूणाम् अन्वयस्य लक्षणमेकं विवृण्वानः कालिदासः इदं वाक्यम् उक्ति। यदि क्षत्रियाः अपि अपराधानुगुणं दण्डमेव विदधति तर्हि ऋषयः तथा कुतो हेतोः न कुर्युः। अपराधानुगुणं शापं प्रयच्छन्तु, परन्तु अपराधाननुगुणं शापं प्रयच्छन्ति चेत् न्याय्यं किमिदम्। अत्र तावत् अनपराधा शकुन्तला इति प्रागेव प्रतिपादितम्। तर्हि अनपराधस्य जनस्य विषयेपि शीघ्रकोपित्वेन शापप्रदानम् अत्यन्तं दुष्टत्वमेव सूचयति ननु। ईदृशानां प्रश्नानाम् उत्तरे तावदसिद्धे कथं नाम वयं प्रसङ्गस्यास्य स्वारस्यं ग्रहीतुं क्षमा भवेम। अतो हि एतेषाम् उत्तरं पर्यालोच्य तदनन्तरमेव नाटके अस्य प्रसङ्गस्य औचित्यं महत्त्वं वा ज्ञातुं शक्यते। अस्य शापप्रसङ्गस्य रहस्यं कीदृशं, स्वारस्यं किं प्रकारकम् इत्यपि ज्ञातुं शक्यते। प्रथमं तावत् इदं वेदनीयं
यत् शकुन्तलायाः विषये यत् तस्याः मौढ्यमेव सर्वस्वमिति तथा न चिन्तनीयम्। पञ्चमेऽङ्के वदति गौतमी तपोवन संवर्धितो अनभिज्ञोऽयं जनः कैतवस्य। परन्तु शकुन्तला प्रतिबोधवती न इति वक्तुं न शक्यते। तस्याः कोपः अकैतवैव लक्ष्यते इत्येवाह दुष्यन्तोऽपि शार्ङ्गरवशारद्वतवचनैः क्रोधितोऽपि सन् पश्यत तस्य मनसः शान्तत्वं। प्रत्युत दुष्यन्तमेव कितवं लक्षयति सा। अतो अत्र तस्याः मुग्धत्वमेव निमित्तीकृत्य तया विहितं सर्वं समञ्जसम् इति साधयितुं न शक्यते। बाल्ये मौढ्यम् अलङ्कारः भवितुमर्हति, परन्तु तारुण्ये प्रौढावस्थायां च केवलं मौग्ध्येन हेतुना मया एवं कृतं। तत्र मुहवैचित्ये इत्यस्मात् धातोः मुग्धमूढशब्दौ निष्पन्नौ। बाल्ये तावत् मौढ्यम् इति तत्र निरूपयितुं युक्तं, परन्तु तारुण्ये वा प्रौढावस्थायां वा तदापि मौढ्यपदं नात्र निवेशनीयं। तत्र तावत् मौढ्यमित्येव उच्यते। उभयत्रापि अज्ञानमेव हेतुः। एवञ्च यदा कश्चन तरुणः भवति तदा तद्वयोनुरूपं ज्ञानं तेन अपेक्ष्यते, निरीक्ष्यते च। एवञ्च दुर्वासो विषये अपचारस्तया विहितः इति प्रथमम् अभ्युपगन्तव्यम्। कुतः? कोऽप्यतिथिर्भवतु तद्विषये सत्कारः आवश्यकः, अपरिहरणीयश्च। किं रूपो अतिथिसत्कारो नाम आसनाशनशय्याभिः अद्भिः मूलफलेन वा नास्य कश्चिद् वसेद्येः शक्तितो अनर्चितो अतिथिः इति प्रोक्तं प्राचीनैः। अतिथिः कश्चन आगतश्चेत् तस्य आसनं दानम्, आसनं देयम्, अशनं देयम्, शय्या निर्मेया, स श्रान्तश्चेत् शयितुमिच्छेत् तदर्थं शय्यापि कल्पनीया। एवञ्च पातुं जलं वा अशितुं मूलफलादीनि वा तस्मै अवश्यं देयानि भवन्ति। इदमपि स्मर्तव्यं यत् यथा येषु दिनेषु प्राक्तने काले होटेल् नाम किमपि नासीत्। तस्मात् साधारणेन अतिथयः अत्यन्तं बुभुक्षवः एव, महत्या क्षुधया पीडिताः एव स्युः। विशेषतश्च दूरादागतेषु अतिथिषु इयं परिस्थितिः युक्तमेव अन्वेति इति न विस्मरणीयम्। अस्माकं प्रीतिपात्राणामपि विषये प्रत्युद्गमनं, कुशलप्रश्नः, मधुराणि वचांसि इत्यादीनि सम्भवन्ति साधारणानां विषये। अर्घ्यपाद्य आचमनीयादि समर्पणं सम्भवति। आदरपात्रभूतानां विषये तावत् एतानि अत्यावश्यान्येव। विशेषतश्च ऋष्याश्रमे ईदृशानाम् उपचाराणाम् अपेक्षा निरीक्षा च अत्यन्तं सहजे। पञ्चयज्ञेषु एकतमः अतिथिसत्कारः। आह मनुः ऋषियज्ञं देवयज्ञं भूतयज्ञं च सर्वदा यथाशक्ति न हापयेत् इति। एतादृश यज्ञ परिहापनं परित्यागः नैव कर्तव्यः इति
सूचितवान् स्पष्टमुक्तवान् मनुः। तत्रैव नृयज्ञो अतिथिपूजनम् इत्युक्तं। तत्र नृयज्ञः नाम अतिथिपूजनम् इत्येव तत्र स्पष्टतया उक्तम्। अतो हि अतिथिपूजनं समेषां कर्तव्यत्वेन आपतितम् अस्मत् समाजे। भारतीयेषु नाम अतिथेर् आदरः प्रथमं कर्तव्यम्। अतिथिदेवो भव इत्येव तैत्तिरीयश्रुतिः। अतिथीनां तिरस्कृतिः इत्थं महते दोषाय। दुर्वाससो वचनमपि तादृशमेव। आह अतिथिपरिभाविनी एव। एष दुर्वासः सुलभकोपो महर्षिः इति अनसूयायाः वचनम्। आस्तां नाम स तथा इति तस्या उक्तिः। स्वयं सः महर्षिरेव एवं उक्ति इति विष्णुपुराणवचनम्। अक्षान्ति सार सर्वस्वं दुर्वाससम् अवेहि माम् इति। इत्युक्ते अक्षमा एव मदीय सार सर्वस्वम् इति स्वतः एव निर्वक्ति सः मुनिः आत्मानं परिचाययति। तस्मिंश्च प्रसंगे ब्रूते प्रियंवदा कोऽन्यो हुतवः दग्धुं प्रभवति इति। दुर्वाससः अग्निस्वरूपम् अत्र प्रतिपादितम् इति खलु वयं चिन्तयामः। वस्तुतस्तु सर्वस्याप्यतिथेर्विषये एतदन्वेति। अग्निरिवज्ज्वलन् अतिथिरभ्यागच्छति इत्येव श्रुतिर्वर्णयति। अर्घ्यपाद्यादिभिः अग्नेस्तस्य प्रशमनं संजायते इत्यपि रूपकद्वारा सूचयन्ति शास्त्रकाराः। एवञ्च अज्ञानतो अपराधा शकुन्तला न हि विभावितमपि मुनिम् इयं परिभावितवती इति अपरः प्रश्नः। अजानता कृतस्य अपराधस्य क्षमा युक्तैव वस्तुतो क्षमैव युक्ता इत्यपि मन्यन्ते जनाः। किमिदम् अन्याय्यम् अत्र एतत् चिन्तनीयम्। परन्तु साधारणजनचिन्तनं परिपाटीयम्। श्रूयतां कालिदासवचनं प्रतिबध्नाति श्रेयः पूज्य पूजा व्यतिक्रमः इति ब्रुवन् कालिदासः अनभिजानतापि विहितस्य पापस्य फलम् अपरिहरणीयम् इति रघुवंशे निरूपयति। पुनरेकवारं वदामि, अनभिजानता अपि विहितस्य पापस्य फलम् अपरिहरणीयम् इति रघुवंशे सः निरूपयति। तत्रापि अविदित्वा विहितो दिलीपापराधः तत्रापि तत् प्रतिविधानम् अवश्यम् आपतितम्। अत्र पुनः शकुन्तला स्वापराधमपि नाभिजानाति। यथा प्रियंवदया वर्णितं, वामहस्तोपहितवदना आलिखितेव प्रियसखी भर्तृगतया चिन्तया आत्मानमपि नैषा विभावयति किं पुनरागन्तुकम् इति। तर्हि अतोऽत्र बह्वपराधं शकुन्तलया। वस्तुतस्तु प्रथमाङ्के कण्ववचनमिदं स्मर्यते वैखानसैः उक्तं दुष्यन्तम् अधिकृत्य। यत् शकुन्तलाम् अतिथिसत्कारे नियुज्य सः महर्षिः सोमतीर्थं प्रयातः इति। यद्यपि अतिथिसत्कारः समेषां कर्तव्यं, कण्वमहर्षेः सूचनं तावत् शकुन्तलायाः कर्तव्यम् इदम् इति। यच्च मुख्यं कर्तव्यं तद्धि मुख्यस्यैव जनस्य वशे। एवं तर्हि शकुन्तलायाः विशिष्टं स्थानं द्योतयति इदं कण्वाश्रमे। अतः कर्तव्यभ्रष्टा शकुन्तला। अतश्च तस्याः शापार्हता। अग्रिमः प्रश्नः,
यथार्ह दण्डस्य दण्डश्च अपराध अननुगुणः न स्यात् यावानेव अपराधः तया विहितः तावानेव स्यात् दण्डः। तत्र कर्म सिद्धांत निरूपक श्लोक एकः प्रसिद्धः पंचतन्त्रे आयात्ययं श्लोकः यस्माच्च येन च यदा च यथा च यच्च यावच्च यत्र च शुभाशुभमात्मकर्म तस्माच्च तेन च तदा च तथा च तच्च तावच्च तत्र च कृतान्तवशादुपैति इति यावत्त्वम् अपराधस्य तावत्त्वमात्रं दण्डस्य इति नियमः प्रकृतावेव सिद्धश्चेत् मुनिभिः किं न पाल्यते इति प्रश्नः। परन्तु अत्रापि यथापराधदण्डत्वं स्पष्टयितुं शक्यते। पतिस्त्वां विस्मरतु इति शापः तस्याः विषये सञ्जातः। किमयं न अत्युग्रः इति प्रश्नः। नैव अपराधानुगुण एव सः इति निरूपयितुं शक्यते। दुर्वासो वाक्य परिशीलनेन दुर्वाससः वचनं किं तस्य वचनमिदं विचिन्तयन्ती यमनन्यमानसा तपोधनं वेत्सि न मामुपस्थितं स्मरिष्यति त्वां न स बोधितोऽपि सन् कथां प्रमत्तः प्रथमं कृतामिव इति अनन्यमनस्कतया दुष्यन्तं चिन्तयन्ती शकुन्तला आसीत्। स च विषयः स्थूलतया ज्ञात एव महर्षिणा। मनोविदेव असौ महर्षिः मनःशास्त्रम् अधीतवानिव तारुण्यारम्भावस्थायाम् अन्यमनस्कतया चित्रलिखितेव काचिदुपविष्टा दीर्घकालम् इति चेत् प्रणयिनः चिन्तयायां सा निमग्ना इति वक्तुं नातीव कष्टं स्यात्। अतः कमपि गाढं विचिन्तयति, कमपि पुरुषं गाढं विचिन्तयति इति स्पष्टमेतदृशेः। विशेषतश्च चिन्तनं विचिन्तनं विचिन्तयन्ती एषा तपोधनेषु अनन्यमनस्कता तपोविषये प्रशस्ता स्वकर्तव्यविषये पराङ्मुखी भूय एवं व्यग्रता अधिक्षेपार्हैव। एवञ्च समागतो अत्र अतिथिः तावत् तपोधनः न साधारणः। मान्येषु कृतो अपराधः भूयान् भवति। तपो हि नाम गूढं दाहात्मकं तेजः इत्यपि शाकुन्तले एव गीयते। तपस्विनी कृतो अपराधः भृशं वर्धते, नितान्तं च पीडयति सागसम् अपराधिनम्। अपरञ्च तपस्वी एषः न दूरे कुत्रचित् स्थित्वा शशाप एनां शकुन्तलायाः निकटमेव आगत्य सः स्थितवान् आसीत्। साधारणेन दूरात् प्रत्युद्गमनस्यैव औचित्यं भवति। विशेषतश्च गौरवपात्रभूतानां विषये वयं साधारणेन प्रीतिपात्राणां विषयेपि एवं कुर्मः। किं पुनः आदरपात्रभूतस्य ऋषेः विषये। परन्तु पुरस्थितमपि ऋषिं
इयं नावलोकयामास इति स्वकीयस्य आगसः औग्र्यं स्वतः सम्पादितं तया। तस्मात् मुनिरुग्रः इति तद्विषये आक्षेपः मास्तु। शकुन्तलायाः आगसः विषये एव, अपराधस्यैव विषये तत्र औग्र्यं लक्षणीयं भवति। एवञ्च पुनः तस्यैव दुर्वाससो वचनस्य परिशीलने इदं ज्ञायते यत् श्लोकस्य पूर्वार्धे शकुन्तलायाः सागस्त्वं दोषित्वं निरूप्य उत्तरार्धे च तत्फलभूतं क्लेशानुभवं सूचयति मुनिः। अत्रापि स्वारस्यं बोध्यं। दण्डोद्घोष समये न्यायालयेषु अपराधिनो अपराधम् उद्घोष्यैव दण्डोद्घोषणं क्रियते। न हि अजानन्नेव दण्ड्यो जनः स्वापराधम् अपराधं विनिवेद्यैव दण्डवचनं युज्यते। अत्रापि सामञ्जस्यं स्पष्टं। तस्मान् मुनिः केवलम् एवमेव क्रुद्ध इति किमपि शप्तवान् इति न, परन्तु तस्याः अपराधः कीदृशः इति तदुल्लिख्य सः स्वदण्डं स्वशापम् उक्तवान्। अपरञ्च अपराधानुरूपो दण्डः इत्यपि तत्रैव वेदितुं शक्यं सुकरञ्च। यत्र दण्डनिपातनसमये दण्डार्हता तस्य सम्यक् निरूप्यते, तदैव दण्डितोऽपि दण्डविषये कोपविमुखः सन् स्वापराधम् अभिज्ञाय सन्तोषेण तत् मृष्यति। तत्र भासकृत अभिषेक नाटके रामः वाली संहार समये यदा वाली आसन्नमरणः तदा तत्समीपम् आगत्य निरूपयन् प्रसङ्गं वदति। दण्डितस्त्वं हि दण्ड्यत्वात् अदण्ड्यो दैव दण्ड्यते इति तस्य दण्डार्हत्वं स्पष्टयति। तेन तृप्तः समाहितः सः वाली रामं प्रशंसति। प्रशस्य सः मरणं प्राप्नोति। एवञ्च शापभागः कः? स्मरिष्यति त्वां न स बोधितोऽपि सन् इति शापवचनम्। अत्राप्यौचित्यं लक्षणीयम्। अन्यमनस्कतया अतिथिं परिभावितवती शकुन्तला एवमेव दुष्यन्तोऽपि तां परिभावयति। तस्य बहुवल्लभत्वात् अन्यस्यां कस्याञ्चित् तस्य मनः सादरं जातं सत् शकुन्तलां विस्मृतवान् असौ इत्यपि प्रत्यभिज्ञानं तस्य नोदेति। उपस्थितं तं ऋषिं सा परिभावितवती। एवमेव दुष्यन्तस्य पुरस्थितां तां सः प्रत्याख्यातवान्। तस्मात् न केवलं तस्याः दूरस्थितायाः विस्मरणं, साधारणेन आङ्ग्लभाषायाम् औट् आफ् सैट् औट् आफ् मैण्ड् इति वदामः। यः दूरे तिष्ठति सः कदाचित् विस्मृतो भवति इति। न केवलं दूरस्थितायाः शकुन्तलायाः विस्मरणं, परं साक्षात् पुरस्थितायाः अपि अनभिज्ञानं शापप्रभावः। यथा पुरस्थितम् एव ऋषिं सा न लक्षितवती, एवमेव पुरस्थितां तां न लक्षितवान् दुष्यन्तः। किञ्च ऋषिस्तां बोधयति। अयमहं भोः इति। साधारणेन चिन्ताव्यग्रस्य पुरतः
एवं वचनम् एव सम्बुद्धिः तस्य मनः चालयति, परन्तु तत्रापि विफलो मुनेर्यत्नः। साक्षादेवमेव दुष्यन्तं बोधयन्त्यपि शकुन्तला तस्य स्मारणे विफला सञ्जाता। कथं सा बोधितवती दुष्यन्तं? त्रेधा सञ्जातं बोधनं कृतं तया। प्रथमं तावत् अवगुण्ठनापनयनेन रूपदर्शनात्। गौतमी तावत् चिन्तयति यत् केनापि हेतुना विस्मृतवान् स्यात् दुष्यन्तः शकुन्तलां, परन्तु तस्याः रूपं यदि पश्यति, विशेषतश्च मुखं यदि पश्यति, तर्हि अवश्यं तस्य प्रतिभिज्ञानं सञ्जायेत एव इति सा एव अपनय अवगुण्ठनम् इत्युक्त्वा तत् करोति। परन्तु तां दृष्ट्वापि दुष्यन्तः न प्रत्यभिजानात्। अपरं रूपदर्शनं संभवति यत् सा अङ्गुलीकं दर्शयामि इति वदति। उत्तमः कल्पः इति दुष्यन्तः वदति, परन्तु तदपि न संभवति। भ्रष्टम् अङ्गुलीकं शकुन्तलायाः। एवं बोधनद्वयं नेत्रयोः सञ्जातम्। अपरं श्रोत्रयोः दीर्घापाङ्गवृत्तान्तश्रावणं। तृतीयं बोधनं सा शकुन्तला दुष्यन्तस्य पुरतः करोति। एवं सर्वप्रकारैर्बोधितोऽपि सन् दुष्यन्तः तां न स्मरति। शापप्रभावः कीदृशः इति अत्र स्पष्टं ज्ञायते। अर्थात् यादृशस्तस्य अपराधः तादृश एव अस्याः शापरूपो दण्डः। अन्तिमे पादे उपमानमेवं दत्तं महर्षिणा, कथां प्रमत्तः प्रथमं कृतामिव इति। सोक्तिमेव विस्मरति प्रमत्तः। मद्यपानान् मत्तः ऐश्वर्यमदमत्तो वा तथा कर्तुं प्रभवति। एवञ्च शार्ङ्गरवः दुष्यन्तविषये ऐश्वर्यमदमत्तस्यादयम् इत्येव विभावयति। परन्तु स एव क्रोधमापन्नः सन् सत्यार्थं ज्ञातुं न प्रभवति। तत्र स्थितेषु कोऽपि न प्रभवति वास्तविकी स्थितिः कीदृशी इति। एवमेव दुष्यन्तः कथां प्रमत्तः प्रथमं कृतामिव इति पुरा किमुक्तवान्? षष्ठेऽङ्के स एव उक्तवान्, एकैकमत्र दिवसे दिवसे मदीयं नामाक्षरं गणय, यावदन्तं यास्यसि तावत् मदीयं श्रद्धान्तं भवति, उपस्थिता भवति इति तत्र सः आश्रवणं कृतवान् तस्याः इत्यादि यदुक्तवान् तत्सर्वं विस्मृतवान् एव अधुना। एवं नाना प्रकारैः युक्तता शापस्य ज्ञायते। मुनिरयं सर्वदा कोपशीलः इत्यपि न मन्तव्यम्। महाभारते कुन्त्याः विषये वरप्रदानं न विस्मृयते। अथ च दयापरत्वम् अपि अस्य अभिज्ञानीयम् अस्माभिः। साधारणेन येन अपराधं तेनैव क्षमा याचितव्या इति हि लोके नियमः। अथापि शकुन्तला पक्षतः अनसूयैव क्षमामयाचत इत्यपि व्याजेन शापसमाप्तिः केनोपायेन इत्यपि सूचयन् मुनिः अत्युदारः इत्येव
चिन्तनीयः। एवं नाना प्रकारैः परिशीलने स्पष्टं ज्ञायते यत् यद् ऋषिः शप्तवान् इमां शकुन्तलां नात्र अन्याय्यं किञ्चिदिति स्पष्टमेव। एवञ्च शकुन्तलायाः कृतस्य अपराधस्य परिणामः उत्तरत्र सर्वत्रापि उत्तरेष्वङ्केष्वपि सम्यगेव लक्ष्यते। आदिमेष्वङ्केष्वपि तत्र तस्य पीठिका कल्पिता सम्यगित्येव वयं कविविषये सादराः भवामः। तच्च कथमिति चेत् कण्वमहर्षिः शकुन्तलायामेव तत् कर्तव्यतया न्यस्तवान्, अतिथिसत्काराय तामेव नियुक्तवान् इति। यथा अधुनैव स्मारितम्, अतिथिसत्कारं सम्यगेव विहितवती कुन्ती इति तस्याः वरं दत्तवान् दुर्वासाः मुनिः। एवञ्च कण्वः तत्र कुतः नासीत् आश्रमे इति प्रश्नस्य उत्तरमपि स्पष्टमेव। दैवमस्याः प्रतिकूलं शमयितुं सोमतीर्थं गतः सः इति। यदा मदीयं दैवम् अननुकूलम् इति वर्तते तर्हि तदर्थं प्रतिविधानं किमपि आचरणीयम् इति उत्सुकः जनः भवति। तदर्थञ्च स्वकीयेषु कर्तव्येषु अवश्यं सः जागरूकः भविष्यति। परन्तु पश्यत शकुन्तलायाः विषयं, यदेव तस्याः कर्तव्यत्वेन विहितं तस्याः प्रीतिपात्रेण तस्याः गौरवपात्रभूतेन महर्षिणा कण्वेन तदेव विस्मृतवती शकुन्तला। एवञ्च अन्यत्रापि शकुन्तलायाः अनवधानं तत्र तत्र लक्ष्यमाणमेव शाकुन्तले नाटके। एवञ्च तां प्रियंवदा स्मारयति, असंभावित अतिथिसत्कारं परित्यज्य शकुन्तला गन्तुं सिद्धा अस्ति। एतच्च दुष्यन्तविषये उच्यमानं वचः। तस्मात् तत्रापि शकुन्तला स्वकर्तव्यविषये सम्यक् अपर्यालोच्य गन्तुमेव प्रस्थिता आसीत्। परन्तु कर्तव्यस्मारणं कर्तव्यं सञ्जातम्। अनसूयायाः उत्तरीयं सखी न युक्तम् अकृतसत्कारम् अतिथिविशेषं विसृज्य स्वच्छन्दतो गमनम् इति। अत्रापि शकुन्तलायाः अनवधानता कस्मिन् विषये, कण्ठोक्त्या यदुक्तं स्वपित्रा यत् अतिथिसत्कारः तावकीनं कर्तव्यम् इति यदुक्तं तद्विषये एव एवं विहितं तया। अपरञ्च तत्र पश्यन्तु, यदा दुष्यन्तस्य दर्शनं भवति तदा तस्याः मनः तपोवन विरोधिनो विकारस्य लक्ष्यभूतास्मि इति सा वदति। तत्रापि तस्याः मनस्विता न लक्ष्यते। परन्तु एतत् प्रदीपतया दुष्यन्तस्य चरितं चिन्त्यताम्। यद्यपि सोऽप्याकृष्टः शकुन्तलया तस्याः रूपेण, लावण्येन, वयसा,
मौग्ध्येन माधुर्येण च तथापि तस्य मनः तस्यैव वशे सर्वदा वर्तते। आदौ तावत् सः चिन्तयति इति यत् सा पश्चात्काले विवाहं करोति वा न वा इति तस्याः परिणयस्य विषये एव आदौ जिज्ञासां प्रदर्श्य पश्चादेव तद्विषये सः भवति। एवञ्च सा क्षत्रियकन्या वा न वा इत्यपि सः पर्यालोचयति। यदि सा ब्राह्मणकन्या आसीत् तर्हि अहमनर्हः तां वोढुम् इति तस्याः विवाहस्य विषया चिन्तां सः परित्यक्तुमपि सिद्धः आसीत्। यदैव सा क्षत्रियकन्या इत्यपि ज्ञातं तदैव तया सह विवाहस्य विषये तस्य आशा वर्धिता। एवञ्च न केवलम् अस्मिन् प्रसङ्गे सा शकुन्तला अपराधा, परन्तु अत्यन्तं प्रीतिमतः केनापि दत्ते वस्तुन्यपि या जागरूकता अपेक्षिता तत्राप्यपराधा शकुन्तला। दुष्यन्तेन प्रीतिपूर्वकम् अङ्गुलीयकं तस्यै दत्तम्, परन्तु शक्रावतार्थे शचीतीर्थवन्दन प्रसङ्गे सा तत्र जले भ्रष्टं तदङ्गुलीयकमपि नावलोकितवती। तत्रापि काचन सहजता अस्ति इति तु वक्तुं शक्यते। दुष्यन्तस्य अङ्गुलीयकं तत् इति कृत्वा तेन हेतुना शकुन्तलायाः अङ्गुलीयकं तत् इति तत्र न साम्यता वर्तते। तस्मात् तत् शिथिलं भूत्वा तत्र जले भ्रष्टं जातम् इत्यपि तत्र औचित्यं यद्यप्यस्ति, तथापि तद्विषये या जागरूकता अपेक्षिता शकुन्तलायाः सा न तद्दर्शितवती इत्यपि अवश्यं स्मरणीयम्। एवं यद्यपि मुग्धा शकुन्तला, यद्यपि अशुद्धहृदया न शकुन्तला, तथापि यादृशी जागरूकता अपेक्षिता सा न दर्शिता तया। अतएव अप्रमत्ततया भाव्यम्। यथा उक्तम्, अप्रमादो ह्यमृतम् अपमादो ह्यमृतं पदम् इति धम्मपदे वचनम्। पमादो मच्युनो पदम् इति। प्रमादं वै मृत्युमहं ब्रवीमि इति सनत्सुजातीयं वाक्यम्। तस्मात् अनवधानता तदा तदा पदे पदे शकुन्तलायाः विषये लक्ष्यते। तस्मात् एवं बह्वपराधा शकुन्तला। एवञ्च स्वापराधस्य अनुरूपं क्लेशं सा अनुभूतवती, परन्तु कण्वमहर्षेः अनुग्रहेण सोमतीर्थं गतेन तस्याः प्रतिकूलस्य दैवस्य प्रशमनं विहितमिति तस्याः कष्टानाम् अन्तः दृष्टः। एवमेव दुर्वाससः प्रसङ्गः नाटकं सर्वथा व्याप्नोति। उत्तराङ्केषु चतुर्थाङ्कात् परेषु सर्वत्र तस्य प्रभावः सम्यगेव लक्ष्यते। पूर्वेषु अङ्केषु तस्य पीठिका कल्पितेव इत्यपि वक्तुं पारयामो वयम्। तस्मात् अत्यन्तं संक्षिप्तोऽयं प्रसङ्गः। तस्य च दुर्वाससो वचनम् एकश्लोकात्मकं तावदेव। सोऽपि रङ्गमञ्चे एव न लोचनगोचरी भवति। पारोक्षेण उक्तः श्लोकः सः। केवलम् अनसूया तस्य पुरतः गच्छति। तत्रापि कालिदासेन किञ्चित् औचित्यं तत्र लक्षितम् इति चिन्तयामो वयं। यत् अनसूया तत्र गता
न प्रियं वद इति। केषुचित् संस्करणेषु प्रियं वद तत्र तम् अनुनेतुं गता इति निरूपितमस्ति पाठान्तरेषु, परन्तु अनसूया गता इत्यत्र औचित्यं महद्वर्तते। अनसूयेति दुर्वाससः मातुः अपि नाम। एवञ्च सा गत्वा तं कथञ्चित् प्रणयति, तोषयति। तस्याः वचने औचित्यम् अत्यन्तमस्ति। सा उक्तवती यत् भगवन् प्रथम इति प्रेक्ष्य अविज्ञाततपप्रभावस्य दुहितृजनस्य भगवता एकोपराधः वर्षयितव्यः। तत्र प्रत्येकमपि पदम् अत्यन्तं महत्त्वपूर्णं वर्तते। भगवन् इति अत्यन्तम् आदरेण सम्बुद्धिः शकुन्तलायाः प्रथमः अपराधः अयं, तस्मात् मर्शयितव्यः। एवञ्च अविज्ञाततपप्रभावस्य जनस्य अपराधः अयम् इति अज्ञानतो हेतुना विहितः इति किञ्चिदेव क्षमामर्हति इति तस्याः वचनं। दुहितृजनस्य इति सा भवतः दुहिता इव, यथा कण्वस्य तथा भवतोऽपि दुहितृभूता इयम् इति मत्वा यथा स्वपुत्रेण स्वपुत्र्या वा कृते अपराधे क्रोधः किञ्चिदिव न्यूनः भवति, एवमेव क्षमा करणीया इति। भगवता इति पुनः तत्र वचनं भगवतो भगवत्वं दयापरत्वं तत् सूचयति, महत्त्वम् औदार्यञ्च सूचयति। अपराधः मर्शयितव्यः इति। मुनेनयम् अत्युदारः गुणः यत् अपराधा शकुन्तला तत्र आगत्य तं मुनिं क्षमां न याचते, परन्तु अनसूया तत् प्रतिनिधीभूय तं याचति इति। ततोपि सः क्षमां दर्शयति। शापस्य अवसानम्। अत्रापि सः उत्तमः मनश्शास्त्रज्ञः, सैकालजिस्ट् इति वक्तुं शक्यते, यत् तादृशः प्रियः दुष्यन्तः तस्यै किञ्चित् वस्तु स्मरणरूपेण दत्तवान् एव स्यात् इति तच्चिन्तनं, तत्सर्वं तत्क्षणे स्फूर्तिः तस्य महर्षेः। तस्मात् अभिज्ञानाभरणदर्शनेन शापो निवर्तिष्यते इति मन्त्रयमाण एव अन्तर्हितः। एवं अनागत्य रंगमंचम उक्त्वा च एकमेव वाक्यं सः मुनिः अखण्डस्य नाटकस्य केन्द्रभूतः इव लक्ष्यते। एवं अनालोचितानि अनालोकितानि अनेकानि वस्तूनि अस्मासु प्रभावं कीदृशं दर्शयन्ति इत्यपि कालिदासेन सम्यक् निदर्शितम्। तत्र महर्षेर्महर्षित्वम् एवं ऋषिकन्यायाः अपराधः कीदृशः इति तत्सर्वं सुभगं प्रतिपादितं कविना इति अस्माभिरपि किञ्चित् सूचितमिति मत्वा विरमामः।